अष्टपञ्चाशः सर्गः। ततः प्रहस्तं निर्यान्तं दृष्ट्वा रणकृतोद्यमम् उवाच सस्मितं रामो विभीषणमरिन्दमः क एष सुमहाकायो बलेन महतावृतः आगच्छति महावेगः किं रूपबलपौरुषः आचक्ष्व मे महाबाहो वीर्यवन्तं निशाचरं राघवस्य वचः श्रुत्वा प्रत्युवाच विभीषणः एष सेनापतिस्तस्य प्रहस्तो नाम राक्षसः लङ्कायां राक्षसेन्द्रस्य त्रिभागबलसंवृतः वीर्यवानस्त्रविच्छूरः सम्प्रख्यातपराक्रमः ततः प्रहस्तं निर्यान्तं भीमं भीमपराक्रमं गर्जन्तं सुमहाकायं राक्षसैरभिसंवृतं ददर्श महती सेना वानराणां बलीयसाम् अभिसञ्जातघोषाणां प्रहस्तमभिगर्जताम् खड्गशक्तिरुष्टेशूलाश्च बाणानि मुसलानि च गदाश्च परिघाप्रास विविधाश्च परश्वधाः धनुंषि च विचित्राणि राक्षसानां जयैषिणां प्रगृहीतान्यराजन्त वानरानभिधावतां जगृहुपादपांश्चापि पुष्पितांस्तु गिरींस्तथा शिलाश्च विपुला दीर्घा योद्धुकामाप्लवङ्गमाः तेषामन्योन्यमासाद्य सङ्ग्रामसुमहानभूत् बहुनामश्मवृष्टिं च शरवर्षं च वर्षताम् बहवो राक्षसा युद्धे बहून् वानरपुङ्गवान् वानरा राक्षसांश्चापि निजघ्नोर्बहवो बहून् शूलैः प्रमथिता केचित् केचित्तु परमायुधैः परिघैराहता केचित् केचित् छिन्ना परश्रुवधैः निरुच्छ्वासा पुनः केचित् पतिता जगतीतले विभिन्नहृदया केचित् यशुसन्धानसाधिताः केचिद्विधा कृता खड्गैः स्फुरन्तपतिता भुवि वानरा राक्षसैशूरैः पार्श्वतश्च विदारिताः वानरैश्चापि संक्रुद्धैः राक्षसौघा समन्ततः पादपैर्गिरिशृङ्गैश्च सम्पेष्टा वसुधातले वज्रस्पर्शतलैर्हस्तैर्मुष्टिभिश्च हता भृशम् वमन् शोणितमास्येभ्यो विशीर्णदशनिक्षणाः आर्तस्वनं च स्वनतां सिंहनादं च नर्दतां बभूव तुमुलःशब्दो हरीणां रक्षसामपि वानरा राक्षसा क्रुद्धा वीरमार्गमनुव्रताः विवृत्तवदनाक्रूराश्चक्रुकर्माण्यभीतवत् नरान्धककुम्भहणोर्
महानाद सुमन्नतः एते प्रहस्तसचिवाः सर्वे जग्नोर्वणोकसः तेषां निपततां शीघ्रं निघ्नतां चापि वानरान् द्विविधो गिरिशृङ्गेण जघानैकं नरान्तकं दुर्मुखपुनरुत्थाय कपे सवे पुलद्रुमं राक्षसं क्षिप्रहस्तं तु समुन्नतमपोत्तयत् जाम्बवांस्तु सुसंक्रुद्धः प्रगृह्य महतीं शिलां पातयामास तेजस्वी महानादस्य वक्षसि अथ कुम्भहनुस्तत्र तारेणासाद्य वीर्यवान् वृक्षेण महता सद्यः प्राणान् सन्त्याजयत्रणे अमृष्यमाणस्तत्कर्म प्रहस्तो रथमास्थितः चकारकदनं घोरं धनुष्पाणेर्वणौकसाम् आवर्त इव संजज्ञे सेनयोरुभयोस्तदा शुभितस्या प्रमेयस्य सागरस्येव निःस्वनः महता हि शरोघेन राक्षसोरणधर्मदः अर्दयामास संक्रुद्धो वानरान् परमाहवे वानराणां शरीरैस्तु राक्षसानां च मेदिनी बभूवाति चिता घोरैः पर्वतैरिव संवृता सामहीरुधिरौघेन प्रच्छन्ना सम्प्रकाशते सञ्चन्ना माधवे मासे फलाशैरिव पुष्पितैः हतवीरौघवप्रान्तु भग्नायुधमहद्रुमाम् शोणितौघमहातोयां यमसागरगामिनीं यकृत्प्लीहमहापङ्कां विनिकीर्णान्त्र शैवलां भिन्नकाय शिरोमीनाम् अङ्गावयवशाद्वलाम् गृध्रहंसवराकीर्णां कङ्कसारससेवितां मेदफेनसमाकीर्णाम् आर्तस्तनीतनिस्वनां तां कापुरुषदुस्तारां युद्धभूमिमयीं नदीं नदीमिव घनापाये हंससारससेविताम् राक्षसाकपिमुख्यास्ते तेरुस्तां दुस्तरां नदीं यथा पद्मरजोध्वस्तां नलिनीं गजयुतपाः ततसृजन्तं बाणौघान् प्रहस्तं स्यन्दने स्थितम् तदर्श तरसा नीलो विधमन्तं प्लवङ्गमान् अद्धूत इव वायुः केमहद्ब्रवलं बलात् समीक्षाभिद्रुतं युद्धे प्रहस्तो वाहिनीपतिः रथेनादित्य त्यवर्णेन नीलमेवाभिदुध्रुवे सद्धनुर्धन्विनां श्रेष्ठो विकृष्य परमाहवे नीलाय व्यसृजद्बाणान् प्रहस्तो वाहिनीपतिः ते प्राप्य विशेखानीलं विनिर्भिद्य समाहिताः
महीं जग्मुर्महावेगारोषिता इव पन्नगाः नीलक्षरैरभिहतो निशितैर्ज्वलनोपमैः सतं परमदुर्धर्षम् आपतन्तम् महाकपिः प्रहस्तं ताडयामास वृक्षमुत्पाट्य वीर्यवान् सत्तेनाभिहतक्रुद्धो नर्दन् राक्षसपुङ्गवः ववर्ष शरवर्षाणि प्लवङ्गानां चमूपतौ तस्य बाणागणानेव राक्षसस्य दुरात्मनः अपारयन् वारयितुं प्रत्यगृह्णान्निमीलितः यतैव गोवृषो वर्षं शारदं शीघ्रमागतम् एवमेव प्रहस्तस्य शरवर्षान् दुरसदान् निमीलिताक्षसहसा नीलस्येः दुरासदान् रोषितशरवर्षेण सालेन महता महान् प्रजघानहयान्नीलः प्रहस्तस्य महाबलः ततो रोषपरितात्मा धनुस्तस्य दुरात्मनः बभञ्ज तरसा नीलो ननाद च पुनः पुनः विधनुसकृतस्तेन प्रहस्तो वाहिनीपतिः प्रगृह्य मुसलं घोरं स्यन्दनादवपुप्लुवे तावुभौ वाहिनीमुख्यौ जातवैरौ तरस्विनौ स्थितोक्षतजसैताङ्गौ प्रभिन्नाविव कुञ्जरौ उल्लिखन्तौ सुतीक्ष्णाभिर्दंष्ट्राभिरितरेतरं सिंहशार्दूलसदृशौ सिंहशार्दूलचेष्टितौ विक्रान्तविजयौ वीरौ समरेष्वणिवर्तिनौ काङ्क्षमाणो यशप्राप्तुं वृत्रवासवयोरिव आजघान तदा नीलं ललाटे मुसलेन सह प्रहस्तपरमायत्तस्ततः शुश्रावशोणितं ततःशोणितदिग्दाङ्गः प्रगृह्य च महातरुं प्रहस्तस्योरसि क्रुद्धो विससर्ज महाकपिः तमचिन्त्य प्रहारं स प्रगृह्य मुसलं महत् अभिदुद्रावबलिनं बलान्नीलं प्लवङ्गमं तमुग्रवेगं संरब्धम् आपतन्तं महाकपिः ततः सम्प्रेक्ष्य जग्राह महावेगो महाशिलाम् तस्य युद्धाभिकामस्य मृदे मुसलयोधिनः प्रहस्तस्य शिलां नीलो मूर्ध्नि तूर्णमपातयत् नीलेन कपिमुख्येन विमुक्ता महति शिला बिभेद बहुधा घोरा प्रहस्तस्य शिरस्तदा सगता सुर्गतश्रीको गतसत्त्वो गतेन्द्रियः पपात सहसा भूमौ छिन्नमूल इव द्रुमः विभिन्नशिरसस्तस्य बहुशुश्रावशोणितम् शरीरादपि शुश्रावगिरे प्रस्रवणं यथा हते प्रहस्ते नीलेन तदकम्प्यं महाबलं राक्षसानामहृष्टानां लङ्कामभिजगामः
नश्येखुस्समवस्थातुं निहते वाहिनीपतौ सेतुबन्धं समासाद्य विशीर्णं सलिलं यथा हते तस्मिंश्च मुमुक्ष्ये राक्षसास्ते निरुद्यमाः रक्षप्रतिगृहं गत्वा ध्यानमुक्तत्वमागताः प्राप्ता शोकार्णवं तीव्रं विसंज्ञा इव ते भवन् ततस्तु नीलो विजये महाबलः प्रशस्यमाण सुकृतेन कर्मणा समेत्य रामेन सलक्ष्मणेन प्रहृष्टरूपस्तो बभूव यूतपः। इत्यार्षे श्रीमद्रामायणे वाल्मीक्यादिकाव्ये युद्धकाण्डे अष्टपञ्चाशः सर्गः।